ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಮೈ ಫುಡ್ ಸ್ಪಿರಿಚುಲಿಟಿ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಸ್ನೇಹಿತರೆ ಇವತ್ತು ನಾನು ಮಹಾಲಕ್ಷ್ಮಿ ಕವಚಂ ಹೇಳಿಕೊಡ್ತೀನಿ ಬರೀ ಯಾವ ಥರ ಐತಿ ಮಹಾಲಕ್ಷ್ಮಿ ಕವಚಂ ನೋಡೋಣ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮಿ ಕವಚಂ ಅಶ್ಯ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮಿ ಕವಚ ಮಂತ್ರಶ ಬ್ರಹ್ಮಋಷಿ ಗಾಯತ್ರಿ ಚಂದ ದೇವತಾ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮೀ ಪ್ರೀತ್ಯರ್ಥ ಜಪೇ ವಿನಿಯೋಗ इन्द्र उवाच समस्तकवचानां तु तेजस्वीकवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते श्रीगुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु श्लोकेषु रहस्यं ब्रह्मणोदितं ब्रह्म उवाच शिरो मे विष्णुपत्नी च ललाटमामृतोद्भवा चक्षुषुषी विशालाक्षि श्रवणे सागराम्बुजा घ्राणं पातु वरारोह जिह्वा माम्नायारूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौमि जानकी पातु भुजौ भार्गवनन्दिनी बाहू द्वौ द्रविणी पातु करौ हरिवराङ्गना वक्षः पातु च श्रीदेवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वराहि शक्तिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसहोदरी इन्दिरा पातु जङ्घेमि पादौ भक्तनमस्कृता नखां तेजस्विनी पातु सर्वाङ्गं करुणामयी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मी हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जत्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामनावाप्नुयात् इति श्रीब्रह्मपुराणे इन्द्रोपदिष्टं श्रीमहालक्ष्मीकवचं सम्पूर्णं श्रीमहालक्ष्मीदेवी नमः श्रीकृष्णार्पणमस्तु